वाराहीकवचस्य त्रिलोचन ऋषिः अनुष्टुप् छन्दः श्रीवाराही देवता ॐ बीजं ग्लौं शक्तिः स्वाहेति कीलकं मम सर्वशत्रुनाशनार्थे जपे विनियोगः। ध्यानं ध्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधिविष्णुहरेन्द्रादिमातृभैरवसेवितां ज्वलन्मणिगणप्रोक्तमकुटामाविलम्बिता अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतैः समस्तैर्विविधं बिभ्रतीं मुसलं हलं पात्वा हिंसानि कवचं भुक्तिमुक्तिफलप्रदं। स्तोत्रं पठे त्रिसन्ध्यं रक्षार्थं घोरशत्रुनिवृत्तिदं वार्ताली मे शिरः पातु घोराही फालमुत्तमम्। नेत्रे वराहवदना पातु कर्णौ तदाञ्जनी घ्राणं मे रुन्दिनी।